श्रीगोमात्रे नमः। शिवस्य 19 अवतारनामानि। शम्भो भव ईशान उग्ररुद्रपशुपतिः शर्ववीरमहादेवः नटराजस्य पिप्पलाः गङ्गाधरा कालाग्नि भैरवा दत्तावधूता सदाशिवा हरिहरः महादेवः नमोऽस्तु ते। शम्भोः शान्तिकारकः, भवः समन्वयकारकः, ईशानः ज्ञानशक्तिसम्पद्दायकः, उग्रः दुष्टसंहारकः, रुद्रः भयशोकविनाशकः, पशुपतिः पशुपक्षादिप्राणरक्षकः, शर्वः दुष्टशक्तिविनाशकः, वीरभद्रः अहङ्कारनाशकः, महादेवः महिमान्वितपुरुषः, गङ्गाधरः गङ्गां धारयते शिरसि, कालाग्निरुद्रः प्रलयकारकः, पिप्पलादः सर्वदोषरोगनिवारकः, नटराजः नाट्यकारकः, भैरवः अन्तिमशक्तिप्रदातः, सदाशिवः शाश्वतमङ्गलकारकः, अवधूतः सन्न्यासी, हरिहरः सन्तानकारकः, दत्तात्रेयः सृष्टिस्थितिलयकारकः।